ஸ்ரீமாத்ரே நமஹ. இந்த காலத்துல எல்லாருக்குமே ப்ராப்ளம்ஸ் இருக்கு. அம்பாள் ரொம்ப கருணை உள்ளவள். அதனால்தான் லலிதா சஹஸ்ரநாமம் அப்படின்ட்டு ஒரு சஹஸ்ரநாமத்தை கொடுத்தாங்க நம்மளுக்கு. நம்மளுக்கு இந்த மாதிரி ப்ராப்ளம் இருக்கிறப்போ ஒரு ஸ்பெஷல் முறையில் அதை படிக்கணும். அது பேர் தான் சம்புடீகரணம் அப்படின்ட்டு. உதாரணத்துக்கு எனக்கு வேலை இல்லைன்னு நினச்சிக்கோங்க. அந்த வேலை இல்லாத போனால் மாகேஸ்வரி மகாதேவி மகாலட்சுமி மிருடப்பிரியா அந்த லைனை வந்து ஒவ்வொரு லைனுக்கும் முன்னாடியும் பின்னாடியும் போட்டு படிக்கணும். நீங்கள் பண்ண வேண்டியது ரொம்ப சிம்பிள். கையில் குங்குமம் எடுத்துக்கணும். அந்த குங்குமத்தை ஒரு ஃபோட்டோவுக்கோ ஒரு விக்கிரகத்துக்கோ ஒரு யந்திரத்துக்கோ கையில் இப்படி குங்குமத்தை பிடிச்சிண்டு இந்த மிருகமுத்திரையில் குங்குமத்தை எடுத்துட்டு எவ்வளோ எடுத்துங்களோ அப்படியே போட்டணும். இந்த இப்படி தள்ளுறது, நகத்தை வச்சுண்டு இப்படி இப்படி கையை க்ளீன் பண்ணுறது, இதெல்லாம் ரொம்ப தப்பு, பண்ணக்கூடாது. இதை எடுத்து அம்பாள் பாதத்து மேலே போட்டு 1.5 மணி நேரம் பிடிக்கும் இந்த ஃபைல் கேட்கறதுக்கு. பொறுமையாக பக்தியோட ஸ்ரத்தையோட அப்பப்போ போட்டால் போதும். குப்பை குப்பையாக அள்ளி போட வேண்டிய அவசியமே இல்லை. கடைசியில் அந்த குங்குமத்தை எடுத்து நெற்றியில் எடுத்துன்னா அதுதான் பிரசாதம். இப்படி 90 நாள் பண்ணணும். இப்படி பண்ணால் நிறைய பேருக்கு இதெல்லாம் சொல்லியிருந்தோம், நிறைய பேருக்கு பலன் கிடைச்சது. எல்லாத்துக்குமே பக்தி, ஸ்ரத்த, நம்பிக்கை இந்த 3 இருக்கணும். எல்லாருமே இந்த ஆடியோ கேட்டுண்டு முறைப்படி அந்த பூஜை பண்ணி பலன் அடையணும்ட்டு அம்பாளை வேண்டிக்கிறோம். ஸ்ரீமாத்ரே நமஹ. अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता रागस्वरूपपाषाढ्या क्रोधाकाराङ्कुशोज्ज्वला। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता मनोरूपेक्षु कोदण्ड पञ्चतन्मात्रसायका। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता निजारुणप्रभापूरमद्यद्ब्रह्माण्डमण्डला। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता चम्पकाशोकपुन्नागसौगन्धिकलसक्कचा। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता कुरुविन्दमणिश्रेणी कनत्कोटीरमण्डिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता मुखचन्द्रकलङ्काभा मृगनाभिविशेषका। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता वदनस्मरमाङ्गल्य गृहतोरणचिल्लिका। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता वक्त्रलक्ष्मी परिवाह चलन्मीनाभलोचना। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता नवचम्पकपुष्पाभा नासादण्डविराजिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता ताराकान्तितिरस्कारि नासाभरणभासुरा। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता कदम्बमञ्जरी क्लुप्तकर्णपूरमनोहरा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता ताटङ्कयुगले भूततपनोडुपमण्डला। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता पद्मरागशिरादत्स परिभाविकपोलभूः। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता नवविद्रुमबिम्बश्रीन्यक्कारिरतनच्छदा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता शुद्धविद्याङ्कुराकारा द्विजपङ्क्तिद्वयोज्ज्वला। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता कर्पूरवीटिकामोदः समाकर्षद्दिगन्तरा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता निजसल्लापमाधुर्यविनिर्भत्सितकच्छपी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता मन्दस्मितप्रभापूरमज्जत्कामे समानसा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अनाकलितसादृश्या चुबुकश्रीविराजिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता कामे सबद्धमाङ्गल्यसूत्रशोभितकन्धरा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता कनकाङ्गदकेयूरकमनीयभुजान्विता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता रत्नग्रैवेयचिन्ताकलोलमुक्ताफलान्विता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता कामेश्वरप्रेमरत्नमणिप्रतिपणस्तनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता नाभ्यालवालरोमाणिलतापलकुचद्वयी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता लक्ष्यरोमलताधारता समुन्नेयमध्यमा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता स्तनभारदलन्मध्या पट्टबन्धवलित्रया। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अरुणारुणकौसुम्भवस्त्रभास्त्वत्कटितटी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता रत्नकिङ्किनिकारम्यरसनादामभूषिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता कामे सज्ञातसौभाग्यमार्दवोरुद्वयान्विता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता माणिक्यमकुटाकारजानुद्वयविराजिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता इन्द्रगोपपरिक्षिप्तस्फरतूणा भजङ्गिका अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता गूढगुल्फा कूर्मपृष्ठजगिष्णुप्रपदान्विता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता नखदीधिति सञ्चन्न नमज्जनतमो गुणा अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता पदद्वयप्रभाजालपराकृतसरोरुहा अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता सिञ्जानमणिमञ्जीरमण्डितश्रीपदाम्बुजा अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता वराळी मन्दगमना महालावण्यसेवतिः अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता सर्वारुणानवद्याङ्गी सर्वाभरणभूषिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता शिवकामेश्वराङ्कस्था शिवा स्वाधीनवल्लभा अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता सुमेरुशृङ्गमध्यस्था श्रीमन्नगरनायिका अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता महापद्माटवी संस्था कदम्बवनवासिनी अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता सुधासागरमध्यस्था कामाक्षी कामदायिनी अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता देवर्षिगणसङ्घातस्तूयमानात्मवैभवा अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता भण्डासुरवधोद्युक्ता शक्तिसेना समन्विता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता सम्पत्करी समारूढः सिन्धुरव्रजसेविता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता चक्रराजरथारूढः सर्वायुधपरिष्कृता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता गेयचक्ररथारूढमन्त्रिणी परिसेविता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता किरिचक्ररथारूढा दण्डनाथा पुरस्कृता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता ज्वालामालिनिकाक्षिप्तमग्निप्राकारमध्यगा अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता भण्डसैन्यवधोद्युक्तशक्तिविक्रमहर्षिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता नित्या पराक्रमाटोपनिरीक्षणसमुत्सुका। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता भण्डपुत्रवधोद्युक्तबाला विक्रमनन्दिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता मन्त्रिण्यम्बा विरचितविशङ्गवधतोषिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता विशुक्रप्राणहरणवाराही वीरनिन्दिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता कामेश्वरमुखालोककल्पितश्रीगणेश्वरा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता महागणेशनिर्भिन्ना विघ्नयन्त्रप्रहर्षिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता भण्डासुरेन्द्रनिर्मुक्ता शस्त्रप्रत्यस्त्रवर्षिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता कराङ्गुलिनखोत्पन्न नारायणदशाकृतिः। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता महापाशुपतास्त्राग्निनिग्धग्धासुरसैनिका। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता कामेश्वरास्त्रनिग्धग्धः सभण्डासुरशून्यका। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता ब्रह्मोपेन्द्रमहेन्द्रादिदेवसंस्तुतवैभवा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता हरनेत्राग्निसन्धग्धः कामसञ्जीवनौषधिः। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता श्रीमद्वाग्भवकूटैकस्वरूपमुखपङ्कजा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता कण्ठादकटिपर्यन्तमध्यकूटस्वरूपिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता शक्तिकूटैकतापन्नकच्यतो भागधारिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता मूलमन्त्रात्मिका मूलकूटत्रयकळेबरा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता कुलामृतैकरसिका कुलसङ्केतपालिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अकुला समयान्तस्था समयाचारतत्परा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता मूलाधारैकनिलया ब्रह्मग्रन्थिविभेदिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता मणिपूरान्तरुदिता विष्णुग्रन्थिविभेदिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता आज्ञाचक्रान्तराळस्था रुद्रग्रन्थिविभेदिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता सहस्राराम्भुजारूढा सुधासाराभिवर्षिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता तटिल्लता समर्षिषट्चक्रोपरिसंस्थिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता महाशक्तिः कुण्डलिनी विसतन्तुतनीयसी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता भवानी भावनागम्या भवारण्यकुठारिका। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता भद्रप्रिया भद्रमूर्तिभक्तसौभाग्यदायिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता भक्तिप्रिया भक्तिगम्या भक्तिवस्याभयापहा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता शाम्भवी शारदाराध्या सर्वाणी शर्मदायिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता शाङ्करी श्रीकरी साध्वी शरच्चन्द्रनिभानना। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता शातोदरी शान्तिमती निराधारा निरञ्जना। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता निर्लेपा निर्मला नित्या निराकारा निराकुला। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता नित्यमुक्ता निर्विकारा निप्रपञ्चा निराश्रया। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता नित्यशुद्धा नित्यबुद्धा निरवद्या निरन्तरा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता निष्कारणा निष्कलङ्का निरुपाधिर्निरीश्वरा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता नीरागारागमदनी निर्मदा मदनाशिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता निश्चिन्ता निरहङ्कारा निर्मोहा मोहनाशिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता निर्ममा ममता हन्त्री निष्पापा पापनाशिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता निःसंशया संशयग्नी निर्भवा भवनाशिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। निर्नासा मृत्युवधने निष्क्रिया निष्परिग्रहा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। निस्तुला नीलचिकुरा निरपाया निरत्यया। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। दुष्टदूरा दुराचारशमनी दोषवज्जिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। सर्वज्ञा सान्द्रकरुणा समानाधिकवज्जिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। माहेश्वरी महादेवी महालक्ष्मीर्मृडप्रिया। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। महारूपा महापूज्या महापातकनाशिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। महामाया महासत्त्वा महाशक्तिर्महारतिः। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। महाभोगा महेश्वर्या महावीर्या महाबला। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। महाबुद्धिर्महासिद्धिर्महायोगीश्वरेश्वरी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। महातन्त्रा महामन्त्रा महायन्त्रा महासना। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। महायागक्रमाराध्या महाभैरवपूजिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। महेश्वर महाकल्प महाताण्डवसाक्षिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। महाकामेश महिषी महात्रिपुरसुन्दरी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। चतुष्षष्टि उपचाराढ्या चतुष्षष्टिकलामयी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। महाचतुष्षष्टिकोटियोगिनी गणसेविता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। मनुविद्या चन्द्रविद्या चन्द्रमण्डलमध्यगा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। चारुरूपा चारुहासा चारुचन्द्रकलाधरा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। चराचर जगन्नाथा चक्रराजनिकेतना। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। पार्वती पद्मनयना पद्मरागसमप्रभा। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। पञ्चप्रेतासनाधीना पञ्चब्रह्मस्वरूपिणी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। चिन्मयी परमानन्दा विज्ञानघनरूपिणी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। ध्यानध्यातृध्येयरूपा धर्माधर्मविवर्जिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। विश्वरूपा जागरणी स्वपन्ती तैजसात्मिका। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। संहारिणी रुद्ररूपा तिरोधानकरीश्वरी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। सदाशिवानुग्रहदा पञ्चकृत्यपरायणा। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। भानुमण्डलमध्यस्था भैरवी भगमालिनी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। पद्मासना भगवती पद्मनाभसहोदरी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। उन्मेषनिमिषोत्पन्न विपन्न भुवनावलिः। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। सहस्रशीर्षवदना सहस्राक्षी सहस्रपात्। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। आब्रह्मकीटजननी वर्णाश्रमविधायिनी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। निजाज्ञारूपनिगमा पुण्या पुण्यफलप्रदा। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। श्रुतिसीमन्तसिन्धूरी कृतपादाब्जधूलिका। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। सकलागमसन्दोह शुक्तिसम्पुटमौक्तिका। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अम्बिकानादिनिधना हरिब्रह्मेन्द्रसेविता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। नारायणी नादरूपा नामरूपा विवर्जिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। ह्रीङ्कारी ह्रीमती हृद्या हेयोपादेयवर्जिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। राजराजार्चिता राज्ञी रम्या राजीवलोचना। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। रञ्जनी रमणीरस्या रणत्किङ्किरिमेखला। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। रमा राकेन्द्रवदना रतिरूपा रतिप्रिया। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। रक्षाकरी राक्षसघ्नी रामा रमणलम्पटा। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। काम्या कामकलारूपा कदम्बकुसुमप्रिया। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। कल्याणी जगती कन्ना करुणारससागरा। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। कलावती कलालापा कान्ता कादम्बरी प्रिया। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। वरदा वामनयना वारुणी मदविह्वला। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। विश्वाधिका वेदवेद्या विन्ध्याचलनिवासिनी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। विधात्री वेदजननी विष्णुमाया विलासिनी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्रक्षेत्रज्ञपालिनी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। क्षयवृद्धिविनिर्मुक्ता क्षेत्रपालसमर्चिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। विजया विमला वन्द्या वन्दारजनवत्सला। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। वाग्वादिनी वामकेशी वह्निमण्डलवासिनी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। भक्तिमत्कल्पलतिका पशुपाशविमोचनी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। संवृता शेषपाषण्डा सदाचारप्रवर्तिका। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। तापत्रयाग्निसन्तप्तः समाह्लादरचन्द्रिका। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। तरुणी तापसाराध्या तनुमध्या तमोपहा। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। चितिस्तत्पदलक्ष्यार्था चिदेकरसरूपिणी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। स्वात्मानन्दलवीभूतब्रह्माद्यानन्दसन्ततिः। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। परा प्रत्यक्तिति रूपा पश्यन्ती परदेवता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। मध्यमा वैखरी रूपा भक्तमानसहंसिका। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। कामेश्वर प्राणनाडी कृतज्ञा कामपूजिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। शृङ्गाररससम्पूर्णा जया जालन्धरस्थिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। ओढ्यानपीठनिलया बिन्दुमण्डलवासिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। रहो यागक्रमाराध्या रहस्तर्पणतर्पिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। सद्यप्रसादिनी विश्वसाक्षिणी साक्षिवज्जिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। षडङ्गदेवतायुक्ता षाड्गुण्यपरिपूरिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। नित्यक्लिन्ना निरुपमा निर्वाणसुखदायिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। नित्या षोडशिका रूपा श्रीकण्ठार्धशरीरिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। मूलप्रकृति अव्यक्ता व्यक्ता व्यक्तस्वरूपिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। महाकामेशनयन कुमुदाह्लादकौमुदी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। भक्तहार्दतमो भेद भानुमद्भानुसन्ततिः। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। शिवदूती शिवाराध्या शिवमूर्तिः शिवङ्करी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अप्रमेया सुप्रकाशा मनोवाचामगोचरा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। चिच्छक्तिचेतनारूपा जडशक्तिजडात्मिका। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। गायत्री व्याहृतिः सन्ध्या द्विजवृन्दनिषेविता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। निःसीममहिमा नित्ययौवनामदशालिनी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। मदघूर्णितरक्ताक्षी मदपाटलगण्डभूः। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। चन्दनद्रवदिग्धाङ्गी चाम्पेयकुसुमप्रिया। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। कुशला कोमलाकारा कुरुकुल्लाकुलेश्वरी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। कुलकुण्डालया कौलमार्गतत्परसेविता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। कुमारगणनाथाम्बा तुष्टिपुष्टिर्मतिधृतिः। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। शान्तिस्वस्तिमती कान्तिर्नन्दिनी विघ्ननाशिनी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। तेजोवती त्रिनयना लोलाक्षी कामरूपिणी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। मालिनी हंसिनी माता मलयाचलवासिनी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। सुमुखी नलिनी शुभ्रू शोभना सुरनायिका। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। कालकण्ठी कान्तिमती क्षोभिणी सूक्ष्मरूपिणी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। वज्रेश्वरी वामदेवी वयोवस्था विभज्जिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। विशुद्धिचक्रनिलया रक्तवर्णा त्रिलोचना। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। खट्वाङ्गादिप्रहरण वदनैकसमन्विता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। पायसान्नप्रिया त्वक्स्था पशुलोकभयङ्करी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अमृतादिमहाशक्तिः समृता डाकिनीश्वरी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अनाहताब्दिनलया श्यामा भावदनद्वया। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। दंष्ट्रोज्ज्वला अक्षमालादिधरा रुधिरसंस्थिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। कालरात्र्यादिशक्त्यौघवृता स्निग्धौदनप्रिया। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। महावीरेन्द्रवरदा रागिण्यम्बा स्वरूपिणी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। मणिपूराब्धिनिलया वदनत्रय संयुता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। वज्रादिकायुधोपेता डामर्यादिभिरावृता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। रक्तवर्णा मांसनिष्ठा गुणान्न प्रीतमानसा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। समस्तभक्तसुखदा लाकिन्यम्बा स्वरूपिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। स्वाधिष्ठानाम्बुजगता चतुर्वक्त्रमनोहरा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। शूलाध्यायुध सम्पन्ना पीतवर्णा अतिगर्विता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। मेधोनिष्ठा मधुप्रीता वन्दिन्यादिसमन्विता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। दध्यन्नासक्तहृदया काकिनी रूपधारिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। मूलाधाराम्बुजारूढा पञ्चवक्त्रास्ति संस्थिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अङ्कुशादिप्रहरण वरदादिनिषेविता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। मुद्गौदनासक्तचित्ता साकिन्यम्बा स्वरूपिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। आज्ञाचक्राब्धिनिलया शुक्लवर्णा षडानना। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। मज्जा संस्था हंसवती मुख्यशक्तिसमन्विता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। हरिद्रान्नैकरसिका हाकिनी रूपधारिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। सहस्रदलपद्मस्था सर्ववर्णोपशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। सर्वायुधधरा शुक्लसंस्थिता सर्वतोमुखी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। सर्वौदनप्रीतचित्ता याकिन्यम्बा स्वरूपिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। स्वाहा स्वधा मतिर्मेधा श्रुतिस्मृतिरनुत्तमा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। पुण्यकीर्तिः पुण्यलभ्या पुण्यश्रवणकीर्तना। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। पुलोमजाक्षिता बन्धमोचनी बन्धुरालका। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। विमर्शरूपिणी विद्या वेदादिजगत्प्रसूः। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। कात्यायनी कालहन्त्री कमलाक्षनिषेविता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। ताम्बूलपूर्तमुखी दाडिमी कुसुमप्रभा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। मृगाक्षी मोहिनी मुख्या मृणानी मित्ररूपिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। नित्यतृप्ता भक्तनिधिर्नियन्त्री निखिलेश्वरी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। मैत्र्यादिवासनालभ्या महाप्रलयसाक्षिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। पराशक्ति परानिष्ठा प्रज्ञानघनरूपिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। माध्वीपानालसामत्ता मातृकावर्णरूपिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। महाकैलासनिलया मृणालमधुदोर्लता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। महनीया दयामूर्तिर्महासाम्राज्यशालिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। आत्मविद्या महाविद्या श्रीविद्या कामसेविता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। श्री षोडशाक्षरी विद्या त्रिकूटा कामकोटिका। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। कटाक्षकिङ्करीभूत कमलाकोटिसेविता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। शिरस्थिता चन्द्रनिभा फालस्तेन्द्रधनुप्रभा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। हृदयस्थानविप्रख्या त्रिकोणान्तरदीपिका। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। दरान्दोलित दीर्घाक्षी दरहासोज्ज्वलन्मुखी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। गुरुमूर्तिर्गुणनिधिर्गोमाता गुहजन्मभूः। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। देवेशी दण्डनीतिस्था दहराकाशरूपिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। प्रतिपन्मुख्यराकान्ततिथिमण्डलपूजिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। कलात्मिका कलानाथा काव्यालापविनोदिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। सचामररमावाणी सव्यदक्षिणसेविता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। आदिशक्तिरमेयात्मा परमा पावनाकृतिः। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अनेककोटिब्रह्माण्डजननी दिव्यविग्रहा। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। क्लीङ्कारी केवला गुह्या कैवल्यपददायिनी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्ति त्रिदशेश्वरी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। त्र्यक्षरी दिव्यगन्धाढ्या सिन्धूरतिलकाञ्चिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। उमा शैलेन्द्रतनया गौरी गन्धर्वसेविता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। विश्वगर्भा स्वर्णगर्भा वरदा वागदीश्वरी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। ध्यानगम्या परिच्छेद्या ध्यानदा ज्ञानविग्रहा। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। सर्ववेदान्तसंवेद्या सत्यानन्दस्वरूपिणी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। लोपामुद्राचिता लीला क्लुप्तब्रह्माण्डमण्डला। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अदृश्यादृश्यरहिता विज्ञात्री वेद्यवज्जिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। योगिनी योगदा योग्या योगानन्दा युगन्धरा। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। इच्छाशक्तिज्ञानशक्तिक्रियाशक्तिस्वरूपिणी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। सर्वाधारा सुप्रतिष्ठा सतसद्रूपधारिणी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमूर्तिरजा जैत्री लोकयात्रा विधायिनी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। एकाकिनी भूमरूपा निद्वैताद्वैतवज्जिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अन्नदा वसुदा वृद्धा ब्रह्मात्यैकस्वरूपिणी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। बृहती ब्राह्मणी ब्राह्मी ब्रह्मानन्दावलिप्रिया। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। भाषारूपा बृहत्सेना भावा भावविविद्यिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। सुखाराध्या शुभकरी शोभना सुलभागतिः। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। राजराजेश्वरी राज्यदाहिनी राज्यवल्लभा। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। राजत्कृपा राजपीठनिवेशितनिजाश्रिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। राज्यलक्ष्मी कोशनाथा चतुरङ्गबलीश्वरी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। साम्राज्यदायिनी सत्यसन्धा सागरमेखला। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। दीक्षिता दैत्यशमनी सर्वलोकवशङ्करी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। सर्वार्धदात्री सावित्री सच्चिदानन्दरूपिणी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। सर्वोपाधिविनिर्मुक्ता सदा शिवपतिव्रता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। कुलोत्तीर्णा भगाराध्या माया मधुमतीमही। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। गणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। स्वतन्त्रा सर्वतन्त्रेशी दक्षिणामूर्तिरूपिणी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। सनकादिसमाराध्या शिवज्ञानप्रदायिनी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। नामपारायणप्रीता नन्दिविद्यानटेश्वरी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। विद्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। लास्यप्रिया लयकरी लज्जारम्भादिवन्दिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। भवदा वसुधा वृष्टिः पापारण्यदवानला। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। दौर्भाग्यतूलवातूला जराध्वान्तरविप्रभा। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता भाग्याब्धिचन्द्रिका भक्तचित्तकेकि घना घना। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता रोगपर्वतदम्भोणि मृत्युदारुकुठारिका। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता महीश्वरी महाकाली महाग्रासा महासना। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता अपर्णा चण्डिका चण्डमुण्डा चरणिशूदिनी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता क्षरक्षरात्मिका सर्वलोकेशी विश्वधारिणी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता त्रिवर्गधात्री सुभगा त्र्यम्बका त्रिगुणात्मिका। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता दुराराध्या दुरादर्शा पाटली कुसुमप्रिया। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता महती मेरुनिलया मन्दारकुसुमप्रिया। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता वीराराध्या विराड्रूपा विरजा विश्रुतोमुखी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता प्रत्यग्रूपा पराकाशा प्रणदा प्राणरूपिणी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता मार्ताण्डभैरवाराध्या मन्त्रिणीन्यस्य राज्यदू। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता त्रिपुरेशी जयत्सेना निस्त्रैगुण्या परापरा। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता सत्यज्ञानानन्दरूपा सामरस्य परायणा। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता कपर्दिनी कलामाला कामधुक्कामरूपिणी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता कलानिधिः काविकला रसज्ञा रससेवितिः। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता परञ्ज्योतिः परन्धाम परमाणुपरात्परा। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता पाशहस्ता पाशहन्त्री परमन्त्रविभेदिनी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। ब्रह्माणी ब्रह्मजननी बहुरूपा बुधार्चिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। प्राणीश्वरी प्राणदात्री पञ्चाशत्पीठरूपिणी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। विशृङ्खला विविक्तस्था वीरमाता वियत्प्रसूः। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। भावज्ञा भवरोगघ्नी भवचक्रप्रवर्तिनी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। छन्दस्सारा शास्त्रसारा मन्त्रसारा तलोदरी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। उदारकीर्तिरुद्दाम वैभवा वर्णरूपिणी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। जन्म मृत्युजरा तप्त जनविश्रान्तिदायिनी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। सर्वोपनिषदुत्कृष्टा शान्त्यतीतकलात्मिका। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। गम्भीरा गगनान्तस्था गर्विता गानलोलुपा। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। कल्पनारहिता काष्ठा कान्ता कान्ताद्धविग्रहा। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। कार्यकारणनिर्मुक्ता कामकेलितरङ्गिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। कनत्कनकताटङ्का लीला विग्रहधारिणी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अजाक्षयविनिर्मुक्ता मुग्धा क्षिप्रप्रसादिनी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अन्तर्मुखसमाराध्या बहिर्मुखसुदुर्लभा। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। त्रयी त्रिवर्गनिलया त्रिस्था त्रिपुरमालिनी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। निरामया निरालम्बा स्वात्मा रामा सुधा श्रुतिः। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। संसारपङ्कनिर्मग्न समुद्धरणपण्डिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। धर्माधारा धनाध्यक्षा धनधान्यविवृद्धिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अयोनिर्योनिनिलया कूटस्था कुलरूपिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। वीरगोष्ठिप्रिया वीरा नैष्कम्यानादरूपिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। विज्ञानकलना कल्या विदग्धा बैन्दवासना। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। तत्त्वाधिका तत्त्वमयी तत्त्वमद्धस्वरूपिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। सामगानप्रिया सौम्या सदा शिवकुटुम्बिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। सव्यापसव्यमार्गस्था सर्वापद्विनिवारिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। स्वस्था स्वभावमधुरा धीरा धीरसमर्चिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। चैतन्यार्घ्यसमाराध्या चैतन्यकुसुमप्रिया। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। सदोदिता सदा तुष्टा तरुणादित्यपाटला। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। दक्षिणा दक्षिणाराध्या दरस्मेरमुखाम्बुजा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। कौलिनी केवलानर्घ्यकैवल्यपददायिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। स्तोत्रप्रिया स्तुतिमती श्रुतिसंस्तुतवैभवा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। मनस्विनी मानवती महेशी मङ्गलाकृतिः। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। विश्वमाता जगद्धात्री विशालाक्षी विरागिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। प्रगल्भा परमोदारा परामोदा मनोमयी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। पञ्चयज्ञप्रिया पञ्चप्रेतमञ्चादिशायिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। पञ्चमी पञ्चभूतेशी पञ्चसङ्ख्योपचारिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता शाश्वती शाश्वतैश्वर्या सर्वदा सर्वमोहिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता धराधरसुता धन्या धर्मिणी धर्मवर्धिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता लोकातीता गुणातीता सर्वातीता शमात्मिका। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता बन्धूककुसुमप्रख्या बाला लीला विनोदिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता सुमङ्गली सुखकरी सुवेषाढ्या सुवासिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता सुवासिन्यच्छन प्रीता शोभना शुद्धमानसा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता बिन्दुतर्पण सन्तुष्टा पूर्वजा त्रिपुराम्बिका। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता दशमुद्रा समाराध्या त्रिपुरा श्रीवशङ्करी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता योनिमुद्रा त्रिकण्डेसी त्रिगुणाम्बा त्रिकोणगा। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अनघा अद्भुतचारित्रा वाञ्छितार्थप्रदायिनी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अभ्यासातिशयज्ञाता षडत्वातीतरूपिणी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अव्याजकरुणामूर्तिरज्ञानध्वान्तदीपिका। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता आबालकोपविदिता सर्वानुल्लङ्घ्य शासना। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता श्रीशिवा शिवशक्त्यैकरूपिणी ललिताम्बिका। अष्टमे चन्द्रविभ्राजदलिकस्थलशोभिता।